शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य स्विरदवघ्रात्या पारिषद्या परश्रतं विघ्नं निघ्नन्ति सततं विश्वत्सेनं तमाश्रये व्यासं वसिष्ठलब्धारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुष्यते नमस्तस्मै विष्णवे प्रभ विष्णवे ॐ नमो विष्णवे प्रभ विष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तखं कमर्चन्त प्राप्नुयुर्मानवा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जवन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् येष मे सर्वधर्माणां धर्मोऽधिकतमो मदः यद्भक्त्या पुण्डरीकाक्षं स्तवैरच्चिन्नरश्रता परमं यो महत्तेजः परमं यो महत्तमः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययपिता यतः सर्वाणि भूतानि भवन्त्याति युगागमे यस्मिंश प्रणयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयावहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाकृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजम् देवकीनन्दनस्रष्टेदि शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खवृन्नन्दकी चक्रीदि कीलकम् शाङ्कदन्वागदादर इत्यस्त्रम् रताङ्गपाणिरक्षोऽव्ययिनि नेत्रम् त्रिसामासामग सामेदि कवचम् आनन्दं परब्रह्मेदि योनिः ऋदुः सुदर्शनकालैरि दिग्बन्धः श्रीविश्वरूपैति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे इति कैङ्गर्यसहस्रनामजपे विनियोगः।
ध्यानम् शिरोदन्वत् प्रदेशे शुचिमणि विलसत् सैकतेर्मौक्तिकानां माला क्लुप्ता सनस्तस्फटिकमणि निपैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीन पुनीयादरि नळिन गथा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनीलश्चन्द्र सूर्यौ च नेत्रे कर्णावाशा शिरौध्यौर्मुखमपि दहनो यस्य वास्तेयमप्तिः अन्तस्थं यस्य विश्वं सुरनरखखगो भोगि गन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवमुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनचतुर्षं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिगृध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांकं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वंदे सर्वलोकैकनाथं नमः समस्तभूतानाम् आदिभूताय भूपृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं च किरीटकुण्डलं सपीतवस्त्रं सरसीरुगेक्षणं सहारवक्षस्तरशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये पञ्चोपचारपूजा लं पृथिव्यात्मने गन्धं समर्पयामि हं आकाशात्मने पुष्पाणि समर्पयामि यं वायवात्मने धूपं आग्रापयामि रं अग्न्यात्मने दीपं दर्शयामि वं अमृतात्मने अमृतं महानैवेद्यं निवेदयामि सं सर्वात्मने सर्वोपचार पूज नमस्कारान् समर्पयामि स्तोत्रम् हरिः ॐ विश्वं विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्ताणुर्भूतातिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूशम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्थविरोध्रुवः अग्राह्य शाश्वतो कृष्णो लोहिताक्षप्रथर्दनः प्रभूतस्त्रिगुब्धामः पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहत् संवत्सरो व्याण प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धिः सर्वादिरच्युदः वृषाकविरमेयात्मा सर्वयोगविनिःसृदः वसुर्वसुमना सत्यः समात्मा संमिदः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषु शिश्रवाः
अमृतशाश्वतस्थाणुर्वरारोहो महातमाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षधर्माध्यक्षकृदाकृदः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्रचतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो जेदा विश्वयोनिपुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघ शुचिरूर्च्छितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महात्युतिः अनिर्देश्यवपुः श्रीमानमेयात्मा महाधृदृः महेश्वासो महीभक्ता श्रीनिवासः सताङ्घतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीषिद्धमनोहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुदपा पद्मनाभप्रजापतिः अमृद्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विशुदात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषश्रग्वी वाचस्पतिरुधारधीः अक्रणी घ्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपाद् आवर्धनो निवृद्धात्मा संवृदः सम्प्रमर्दनः अहत् संवर्तको वह्निरणिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृदः साधुर्जह्नुन्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृत् शुचिः सिद्धार्थ सिद्धसङ्कल्प सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसाहरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहत्रूपः शिविविष्टप्रकाशनः ओजस्तेजोतुदिदरप्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो बालो शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नगुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदितप्राणप्राणदो वासवानुजः अभां निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्धस्कन्धधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृद् महद्विरुत्तो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समिदिञ्जयः विक्षरो रोहितो मार्गो हेदुर्दामोदरः सह महीधरो महाभागो वेगवानमिदाशनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदोत्रुवः परद्धि परमस्पष्टदुष्टपुष्टसुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषप्राणप्राणदप्रणवपृदुः हि
हिरण्यगर्भक्षत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुसुदत्सनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुर्प्रमाणं बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अणिर्विण्णस्तविष्टो भूर्धर्मयूभो महामतः नक्षत्रनेमिर्नक्षत्रीशमः श्यामः समीहनः यज्ञयिज्ञो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुखोषः सुखदः सुहृद् मनोहरोचितः क्रोधो वीरबाहुः विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्महृत् वत्सरो वत्सलो वत्सी रत्नगद्भोधनेश्वरः धर्मगुद्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः खभस्ति नेमि सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवमृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानकम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृदभः सोमपुरुजित्पुरुसत्तमः विनयो जय सत्यसन्तो दाशार्हः सत्त्वदम्पतिः जीवो विनयिता साक्षी मुकुन्दो मिदविक्रमः अम्भो निधिरनन्तात्मा महो दधिशयोऽन्धकः अजो महार्ह स्वाभाव्यो जिता मित्रप्रमोदनः आनन्दोऽनन्दनोऽनन्दः सत्यधर्मातृविक्रमः महर्षी कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रुतशात्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रकदातरः वेदास्वाङ्गोचितः कृष्णो दृढः शङ्कर्षणोऽस्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो त्रिविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिसामासामगस्सामनिर्वाणं भेषजम्बिषक् सन्न्यासकृच्छमश्शान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता सेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमताम्बरः श्रीधः श्रीश श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उतीर्णः सर्वदस्सक्षूरणीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युम्नो मिदविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृदागमः अणिर्देश्यवपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्महृद्ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्ञा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोधारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुदेता वसुप्रतः वसुप्रतो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः
शूरसेनो यदुश्रेष्ठ सन्निवासस्तु यामुनः भूतावासो वासुदेवः सर्वासुनिलयो नरः दर्भः दर्भदो दृप्तो दुर्तरोता अपराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशतानः एकोनैकसवर्क किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदिः वीरः विषमशून्यो घृताशीरचलच्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकतृग् सुमेधामेधजो धन्य सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गस्तुतन्दुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वाजसनशृङ्गी जयन्तः सर्वविज्ञैः सुवर्णबिन्दुरक्षोऽप्य सर्ववागीश्वरेश्वरः महाह्रदो महाकर्तो महाभूतो महानितिः कुमुदकुन्दरकुन्दपर्जन्यपावनोऽनिलः अमृतांशो मृदवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदसिद्धशत्रुजिच्छत्रुदाभनः न्यक्रोधो दुम्बरोष्वत्तश्चाणूरान्ध्रनिषूदरः सहस्राक्षी सब्दजिह्वः सप्तैता सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयहृद्भयनाशनः अणुर्बृहत्कृशस्तूलो गुणभिन्निर्गुणो महान् अधृदस्वधृदस्वास्य प्राघ्वंशो वंशवर्धनः फारभृत्कथितो योगी योगीशः सर्वकामतः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमोऽयमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होर्हप्रियकृत्प्रीतिवर्धनः विहाय सकतिर्ज्योतिः सुरुषित्पुदबुग्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुदबुक्पोक्ता सुकतो नैकजोऽग्रजः अणिर्विण्णः सदामर्षी लोकधिष्ठानमत्पुदः सनात् सनातनतमः कपिलः कपिलव्ययः स्वस्तिदः स्वस्ति हृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रकुण्डलीचक्री विक्रम योजितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः शमिनाम्बरः विद्वत्तमो वीतपय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वगः सप्तदाचारप्राणदप्रणवप्पणः प्रमाणं प्राणनिलयप्राणभृत्प्राणजीवनः तत्त्वं तत्त्ववितेकात्मा जन्ममृत्युजरादिकः भूर्भुवः स्वस्तरस्तारः सविता प्रपितामगः यज्ञो यज्ञपदिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञहृद्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तगृह्यह्यगुह्य मन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैकालः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः
शङ्खभृन्नन्दकी चक्री शार्कदन्वाकदादरः रथाङ्गबाणिरक्षोप्यः सर्वप्रहरणायुतः श्री सर्वप्रहरणायुत ॐ नम इति वनमालीकदी शार्की शङ्खी चक्री जलन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी शार्की शङ्खी चक्री जलन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी शार्की शङ्खी चक्री जलन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति तं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तको ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्यस्य दोद्धाय शुचिस्तत्कतमानसः सहस्रं वासुदेवस्य नाम्नामेदत् प्रकीर्तयेत् यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्य रोगातुतिमान् बलरूपगुणान्वितः रोगात्तोमुच्यते रोगात् बद्धोमुच्येत बन्धनात् भयान्मुच्येत भीदस्तोमुच्येतापन्न आपतः दुर्गाण्यतितरत्याशु पुरुषपुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मद्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनादनं न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमधीयानश्रक्ता भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीहृदि स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्रौः सचन्द्रार्कनक्षत्राकं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण वितृदानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सराचरम् इन्द्रियाणि मनोबुद्धिस्सत्त्वं तेजोबलं धृति वासुदेवात्महान्याहुक्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तदा शाङ्ख्यं विद्याशिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेत्ययिष्येत् पुरुषश्रेयप्राप्तुं शुकानि च विश्वेश्वरमजं देवं जगदप्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवं नम इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभः सुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच
योमाम नाम सहस्रेण स्तोतुमिच्छति पांडव सोहमेकेन श्लोकेन स्तुतयेव न संशयः स्तुतयेव न संशय ओम नमः इति व्यास उवाच वासनाद् वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिष्याम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे ब्रह्मोवाच नमोऽस्त्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नम ॐ नमः इति सञ्जयुवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूति त्रिभानीतिर्मधिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूना विनाशाय चतुष्कृता धर्म संस्थापनार्थाय संभवामि युके युके आर्ताः विषन्नाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाशु किनु भवन्तु कायेन वाचा मनसेन्द्रियैर्वा भुक्त्यात्मना वा प्रकृतेष्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।